सतै पञ्जबि राविद्ध शरैः शिरसि वानरः उत्पपादनदन् व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीर शरद सज्जकार्मुकः किरञ्शर सदैर्धिष्णैरभिभेदे महाबलः शक्वविर्वारयामास तं व्योम्नि सरवर्षिणम् वृष्टिमन्दं वयोधान्ते वयोधमिव मारुतः अर्ध्यमानस्तजस्तेन दुर्धरेणानिलात्मजः चकार निनदं भूयो व्यववर्तत स वेगवान् सदुरु सहसोत्पत्य दुर्धरस्य रते हरि निपपाद महावेगो विद्युर्राचिर्गिराविव ततः स मदिताष्टं स्वं रथं भग्नाक्षकूबरं विहायन्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोक्षौ दुर्दक्षा उत्भेदुरधिरन्दमौ सप्ताभ्यं सहसोद्भत्य विष्टितो विमलम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्य बिभीतः कपि दयोर्वेगवदोर्वेगं विनिहत्य महाबलः निपपाद पुनर्भूमौ सुपर्णसमविक्रमः शशानवृषमासाद्य तमुद्घाट्य च वानरः दावुभौ राक्षसौ वीरौ जगान भवनात्मजः।